नमो नमः। इदं मैत्री संस्कृत संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमन्त्री नरेन्द्र मोदी ह्यः राजस्थाने 1.05 लक्षकोटिरूप्यतोपधिकां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च विहितवान्। अनेन राज्ये आधारभूत संरचनायाम् ऊर्जायां परिवहने उद्यमसृजने च तीव्रता आयास्यति। स्वस्य यात्रायां प्रधानमन्त्रिणा जोधपुर विमानपट्टने नूतनस्य टर्मिनल भवनस्य उद्घाटनं कृतम्। तदनन्तरं सः बालोतरा मण्डलस्य पच्चपदरा क्षेत्रे देशस्य अत्याधुनिकं ग्रीनफील्ड रिफाइनरी सह पेट्रोकेमिकल कॉम्प्लेक्स इत्येतत् राष्ट्राय समर्पितवान्। अत्रान्तरे तेन जयपुर मेट्रो द्वितीय चरणस्य शिलान्यासः अपि आभासी माध्यमेन कृतः। अस्मिन् अवसरे जनसभां सम्बोधयन् प्रधानमन्त्रिणा प्रोक्तं यत् पश्चिम एशिया क्षेत्रस्य संघर्षेण 21तमायाः शताब्द्याः महत्तमः ऊर्जा संकटः समुत्पन्नः, किन्तु भारतेन समयोचितनिर्णयैः कूटनीत्या च एषः कालः सम्मुखीकृतः। पूर्वं भारतं 25-26 देशेभ्यः ऊर्जा आयातं करोति स्म। इदानीं तत् 40 देशेषु विस्तारितम्। सः सबलं प्रावोचत् यत् वैश्विक उत्पाते अपि सर्वकारेण वातेन्धनस्य मूल्यं 2000 रूप्यकाणां स्थाने केवलं 50-900 रूप्यकेषु नियन्त्रितम्। केन्द्रीय गृह मन्त्रालयेन विधि विरुद्ध क्रियाकलाप निवारण अधिनियमान्तर्गतं पाकिस्ताने स्थिताः 23 जनाः आतङ्कवादित्वेन उद्घोषिताः। एते सर्वे जैश ए मोहम्मद लश्कर ए तैयबा इत्यादिभिः आतङ्कवादी संघटनैः सह सम्बद्धाः आसन्। मन्त्रालयेन न्यगादितं यत् देशस्य नागरिकाणां सुरक्षायै सर्वकारः प्रत्येकम् आतङ्कवादी सञ्चालं विनिष्टुं कृतसङ्कल्पः अस्ति। ह्यः घोषितेषु 23 आतङ्कवादिषु 17 पाकिस्तानदेशस्य नागरिकाः, 6 च भारतीय नागरिकाः सन्ति। परञ्च साम्प्रतम् इमे पाकिस्तान अधिकृत्य जम्मू कश्मीरात् च आतङ्कवादी गतिविधीन् सञ्चालयन्ति। एते आतङ्कवादिनः भारत विरोधी कृत्येषु शस्त्रास्त्र तस्करेषु निधि संग्रहादिषु संलग्नाः सन्ति। अस्याः घोषणायाः परं राष्ट्रीय अन्वेषणस्य अभिकरणेन एतेषां वित्तीय स्रोतांसि अवरोधुं शक्यन्ते, सम्पत्तिश्च स्वायत्तीकर्तुम् अपि शक्यन्ते। व्यापकरूपेण प्रवृत्तं चलच्चित्र वञ्चनावृत्तमाधृत्य भारत सर्वकारेण टेलीग्राम संस्थायाः कृते आधिकारिकी सूचना प्रसारिता। आधिकारिकस्रोतेभ्यः प्राप्तानुसारं प्रशासनेन टेलीग्राम संस्था वञ्चना प्रसारितेभ्यः चलच्चित्रेभ्यः OTT विषय वस्तुभ्यः सद्यः प्रतिबन्धात्मकं पदक्षेपं वोढुं समाविष्टा। अस्य संवाद मंचस्य प्रबन्धकाः आगामिषु 15 दिनेषु स्वीकृत कार्याचरणस्य प्रतिवेदनं प्रेषितुं निर्दिष्टाः। भारत इस्राएल देशयोः मध्ये सञ्जातः द्विपक्षीय निवेश सन्धिः ह्यः अर्थात् जुलै मासस्य 5 दिनाङ्कात् आधिकारिकरूपेण प्रवृत्तो जातः। अयं हि ऐतिहासिकः सन्धिः गतवर्षे डिसेम्बर् मासे नवदेहल्यां हस्ताक्षरितं गतः। उपराष्ट्रपतिः CP राधाकृष्णन्, प्रधानमन्त्री नरेन्द्र मोदी च ह्यः स्वामी विवेकानन्दस्य पुण्यतिथौ तस्मै सादरं श्रद्धाञ्जलिं समर्पितवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी ह्यः डिजिटल परिष्कारैः उपभोक्तृ न्यायं सुदृढीकर्तुं सर्वकारस्य प्रयत्नान् रेखाङ्कितवान्। केन्द्रीय मन्त्रिणा प्रह्लाद जोशिनः लेखं प्रकाशयन् श्री मोदी अवदत् यत् सम्बद्ध पक्षैः सह व्यापक मन्त्रणायां परम् ई-जागृति मञ्चः परिष्कृतः, येन उपभोक्ता न्याय क्षेत्रं संरचनात्मक डिजिटल परिवर्तनस्य कश्चन प्रमुखाधारत्वेन सिद्धो जातः।
भारत ऋतुविज्ञान विभागेन विज्ञापितं यत् आगामिषु चतुर्दिवसेषु मध्यभागे गुजरात राज्यस्य कतिपयेषु अन्यभागेषु हरियाणा पंजाब राजस्थान प्रान्तानां विशिष्टेषु क्षेत्रेषु प्रावृट्स्थितिः सर्वथा अनुकूला वर्तते। विभागेन अनेन मध्यप्रदेश तटीय कर्नाटक पूर्व राजस्थान तेलंगाना विदर्भ क्षेत्रेषु अतिवृष्टेः पूर्वसूचना प्रदत्ता इति वार्ताः। धन्यवादाः।